दशमस्कन्धः अथ सप्तसप्ततितमोऽध्यायः 77th chapter रागं नाटै श्रीशुक उवाच स तूपस्पृश्य सलिलं दंशितो धृतकार्मुकः नयमां द्युमतः पार्श्वं वीरस्येत्याहसारथिम् विदमन्तं स्वसैन्यानि द्युमन्तं रुक्मिणीसुतः प्रतिहृत्य प्रत्यविध्यन् आचारैः अष्टभिः स्मयन् चतुर्भिः चतुरो वाहान् सूतमेकेन चाहनत् द्वाभ्यां धनुश्च केतुं च शरेणान्येन वैशिरः गदसात्यखिसाम्भाद्या जग्मुः सौभपतेर्बलम् पेतुः समुद्रे सौभेयाः सर्वे सञ्छिन्नकन्दराः एवं यदूनां शाल्वानां निघ्नतामितरेतरम् युद्धं तृणवरात्रं तत् अभूत् तुमुलम् उल्बणम् इन्द्रः प्रस्थं गतकृष्ण आहूतो धर्मसूनुना राजसूयेत निर्वृत्ते शिशुपाले च संस्थिते कुरुवृद्धाननुज्ञाप्य मुनींश्च ससुतान् प्रेतान् निमित्तानि अतिघोराणि पश्यन् द्वारवतीं ययो आगजालविहायात् आर्यं श्राविसङ्गतः राजन्याः चैद्यपक्षीया नूनं मन्युः पुरी मम वीक्ष्य तत्कदनं स्वानां निरूप्य पुररक्षणं सौभं च शाल्वराजं च दारुकं प्राह केशवः रथं प्रापय मे सूत शाल्वस्यान्तिकमाशु वै सम्भ्रमस्तेन कर्तव्यः मायावी सौभराडयम् इत्युक्तश्चोदयामास रथमास्ताय दारुकः विशन्तं ददृशुः सर्वे स्वे परे चारुणार्जुनम् शाल्वश्च कृष्णमालोक्य हतप्रायबलेश्वरः प्राहरत् कृष्णसूताय शक्तिं भीमरवामृदे ताम् आपतन्तीं नभसि महोत्कामिवरंहसा भासयन्तीं दिशः शौरिः सायकेश तदाच्छिनत् तं शिशोडशभिर्विद्ध्वा बाणी सौभं चखे भ्रमत् अविद्यच्छरसन्दोहैः कंसूर्य इव रश्मिभिः शाल्वः शौरेस्तुतो सव्यं सशार्ङ्गं शार्ङ्गदन्वनः बिभेद न्यपदधस्तात् शार्ङ्गमासीत् तदद्भुतम् आहाकारो महानासीत् भूतानां तत्र पश्यदा विनद्य सौभराडुच्चैः इदमाह जनार्दनम् यत्त्वया मूढनः सख्युः भ्रातुर्भार्या हृतीक्षताम् प्रमत्तस्य सभामध्ये त्वया व्यापादितः सखा तन्त्वाद्य निशितैर्बाणैः अपराजितमानिना नयामि अपुनरावृत्तिं यदि दृष्टेर्भ्रमा ममाग्रदः श्रीभगवानुवाच वृथा त्वं गत्तसे मन्द स पश्यसि अन्तिकेऽन्तकं पौरुषं दर्शयन्ति स्म शूरान् बहुभाषिणः इत्युक्त्वा भगवान् शाल्वं गदया भीमवेगया तदाडजत्रौ संरब्धः स च कम्पे वमन्नसत् गदायां सन्निवृत्तायां शाल्वस्तु अन्तरदीयत ततो मुहूर्तागत्य पुरुषशिरसाच्युतं देवक्या बृहितो स्फीति दत्त्वा प्रागवचोरुदन् कृष्ण कृष्ण महाभागो पिता मे पितृवत्सल पिता ते पितृवत्सल बद्ध्वा पनीतः शाल्वेन सौनिकेन यथा पशुः विषम्य विप्रियं कृष्णो मानुषीं प्रकृतिं गतः विमनस्को गृणीस्नेहात् बभाषे प्राकृतो यथा कथं रामम् असम्भ्रान्ता जित्वा जेयं सुरासुरैः शाल्वेन अल्पीयसा नीतः पिता मे बलवान् विधिः इति ब्रुवाणे गोविन्दे सौभरात् प्रत्युपस्थितिः वसुदेवमिवानीय कृष्णं चेदमुवाच सः एष जनिता धातो यदर्थमिह जीवसे परिष्ये वीक्षतस्येयमम् ईशश्चेत् पाहि बालिश एवं निर्भत्स्य मायावी खट्केनानकदुन्दुभेः उत्कृत्य शिर आदाय हस्तं सौभं समाविशत् ततो मुहूर्त प्रकृतावुपप्लुतः स्वबोध आस्ते स्वजनानुषङ्गतः महानुभावस्तद् अबुध्यदा सुरी मायां स शाल्वः प्रसृता मयोदिताम् न तत्र दतं न पितुः कलेवरम् प्रबुद्ध आजौ समपश्यदच्युतः स्वाप्नं यथा चाम्बरचारिणं रिपुं सौभस्तमालोक्य निघन्तुमुद्यतः एवं वदन्ति राजर्षे ऋषयः केचनान्विताः यत्स्ववाचो विरुध्येत नूनं तेन स्मरन्त्युत क्व शोकमोहो स्नेहो वा भयं वा ये अज्ञसम्भवाः
क्वचाखण्डित विज्ञान ऐश्वर्यः ऐश्वर्यस्तु अखण्डितः यत्पादसेवोर्जितयात्मविद्यया हित्वाति अनाध्यात्म विपर्ययग्रहम् लभन्त आत्मीयम् अनन्तमेश्वरम् कुतो न मोहक परमस्य सद्गतेः तं शस्त्रपूगैः प्रहरन्तमोजसा शाल्वंशदैः शौरिरमोघ विक्रमः विद्वाक्षिणद्वर्मदनुशिरोमणिम् सौभं शस्त्रोर्चुकतया रुरोजः तत्कृष्टहस्तेरितया विचूर्णितम् पपाततो ये गदया सहस्रदा विसृज्य तद्भूतलम् आस्तितो गदामुद्यम्य शाल्वोच्चितम् अभ्यगाधृतम् आधावदस्तगदम् तस्य बाहुम् भल्लेन चित्वा तर्ताङ्गमद्भुतम् वदाय शाल्वस्य लयार्कसन्निभम् बिभ्रद्बभौ सार्कैवोदयाचलः जहारतेनैव शिरः सकण्डुलम् किरीटयुक्तम् पुरुमायिनो हरिः वज्रेण वृत्रस्य यथा पुरन्दरो बभूव आहा इति वचस्तदा नृणाम् तस्मिन् निपतिते पापे सौभे च गदया हतेन दुन्दुभयो राजन् दिवि देवगणेरिताः सखीनाम् अपचितिम् कुर्वन् दन्तवक्त्रो रुषाभ्यगात् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे सौभवदो नाम सप्तसप्ततितमोऽध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। सर्वत्र गोविन्द नाम संकीर्तनम्। गोविन्द गोविन्द।